ध्यानमन्त्र एक सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलि स्फुरत् तारानायकशेखरां स्मितमुखी आपीनवक्षोरुहा पाणिभ्याम् अलिपूर्णरत्नचषकम् रक्तोत्पलं बिभ्रतिम् सौम्यां ध्यान ध्याये परामम्बिता ध्यानमन्त्रदोन् अरुणां करुणातरङ्गिताक्षी धृतपाशाङ्कुशपुष्पबाणचापा अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानि ध्यानमन्त्रतीनि ध्यायेत्पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षी हेमाभाम्पितवस्त्रां करकलितलसद्धेम पद्मां वराङ्गी सर्वालङ्कारयुक्तां सततमभयदां भक्तनम राम भवानी श्रीविद्यां शान्तमूर्ति सकलसुरनुतां सर्वसम्पत्प्रदात्री ध्यानमन्त्रचार सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसिते क्षणां सशर्चापपाशाङ्कुशाम् अशेषजनमोहिनी अरुणमाल्यभूषाम्बरा जपा कुसुमभासुरां जपविधौ स्मरेदम्बिका